గురుభ్యో నమః. ఉభయ జగద్గురులకు, సమస్త గురు పరంపరకు, వేదవ్యాస మహర్షికి, ఆది శంకరాచార్యుల వారికి మరియు ఈ పవిత్ర సభకు విచ్చేసిన పెద్దలకు, గురువులకు, భక్తులకు నా హృదయపూర్వక నమస్కారాలు. ఈరోజు ఆషాఢ పౌర్ణమి, అంటే గురు పౌర్ణమి. భారతీయ సంస్కృతిలో గురువు స్థానం అత్యున్నతమైనది. మన శాస్త్రాలు గురు బ్రహ్మ గురుర్విష్ణు గురుర్దేవో మహేశ్వర అని గురువును పరబ్రహ్మ స్వరూపంగా కీర్తించాయి. ఈ పవిత్ర దినాన వేదాలను విభజించి మహాభారత పురాణాలు వంటి అమూల్య గ్రంథాలను అందించిన మహర్షి వేదవ్యాసుల వారిని స్మరించుకుంటాం. అలాగే అద్వైత సిద్ధాంతాన్ని ప్రపంచానికి చాటి చెప్పిన జగద్గురువు ఆది శంకరాచార్యుల వారిని స్మరించుకుంటాం. ఈ సందర్భంగా శృంగేరి శారదా పీఠాధీశ్వరులు, ఉభయ జగద్గురువులు, అనంత విభూషితులు, పరమపూజ్య శ్రీ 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 భారతీ తీర్థ మహాసన్నిధానం వారు, పరమపూజ్య శ్రీ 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 విధుశేఖర భారతి సన్నిధానం వారి దివ్య అనుగ్రహ ఆశీస్సులతో ప్రారంభమైన శ్రీ శారదా శంకర భక్తి సుధా బాల వికాసన్ ట్రస్టు, శ్రీ వేదాంత భారతి సౌందర్యలహరి శిష్య బృందం, నారాయణం పద్మభువనం వసిష్ఠం శక్తిం చ తత్పుత్ర పరాశరం చ వ్యాసం సుఖం గౌడపాదం మహాంతం గోవింద యోగీంద్రమదాస్య శిష్యం శ్రీశంకరాచార్యమదాస్య పద్మపాదాం చ హస్తామలకం చ శిష్యం తతోటకం వార్తికారమన్యా సంస్మాన్ గురుం సంతతం ప్రణతోస్మి. ఆదౌ మధ్యే అంతే విష్ణుర్దేవ సదాశివమూర్తిత్రయాయ దత్తాత్రేయాయ నమో నమః. జ్ఞానానందమయం దేవం నిర్మలం స్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవనుపాస్మహే. శంకరం శంకరాచార్యం కేశవం బాదరాయణం సూత్రభాష్యకృతం వందే భగవంతం పునః పునః. శరదిందు వికాసి మందహాసాం స్ఫురదిందీవరలోచనాభిరామం అరవింద సమాన సుందరాస్యాం అరవిందాసన సుందరీముపాస్మహే. శంఖారూపేణ మచ్చిత్తం పంకీకృతమవోద్యయా కింకరీయస్య సామాయ శంకరాచార్యతమాశ్రయే. శ్రీ సచ్చిదానంద శివాభినవ నృసింహభారత్యభిధాన్ విద్యానిధీన్ మంత్రనిధీన్ సదాత్మనిష్టాన్ భజే మానవ శంభురూపాం. సదాత్మధ్యాననిరతం విషయేభ్య పరాన్ముఖం నౌమి శాస్త్రేషు నిష్ణాతం చంద్రశేఖర భారతీం. వివేకినం మహాప్రజ్ఞం ధైర్య ఔదార్య క్షమానిధిం సదాభినవపూర్వంతం విద్యాతీర్థగురుం భజే. అజ్ఞానాం జాహ్నవీతీర్థం విద్యాతీర్థం వివేకినాం సర్వేషాం సుఖదం తీర్థం భారతీతీర్థమాశ్రయే. విద్యా వినయ సంపన్నం వీతరాగం వివేకినం వందే వేదాంతతత్వజ్ఞం విధుశేఖర భారతీం. ఈ స్తోత్రపారాయణాలన్నీ జగద్గురువుల స్తోత్రాలు గురు పరంపరతో ప్రారంభమై ముందు గణేష భుజంగ స్తవాన్ని స్తోత్రం చేస్తూ, ఆ తర్వాత సౌందర్యహరి, ఆ తర్వాత చిన్న భజన కార్యక్రమం, సంగీత కార్యక్రమంతో ఈ కార్యక్రమం మనం ఈరోజు గురు పౌర్ణాన్ని ఇంత అద్భుతంగా చేసుకుంటున్నాము. ఈ చేసుకోవడానికి అవకాశం ఇచ్చినటువంటి కాశీరావు గారికి, ధర్మాధికారి గారికి మా ప్రత్యేక ధన్యవాదాలు మేము తెలియజేసుకుంటూ కార్యక్రమాన్ని ప్రారంభించుకుంటున్నాం. గణాధీశమీశానసూనుంతమీడే విచిత్ర స్ఫురద్రత్నమాల కిరీట కిరీటోల్లస చంద్రరేఖా విభూషైకభూషం భవదంసయ గణాధీశమీశానసూనుంతమీడే దృశమూలు చలద్భూలత విభ్రమ భ్రాజద మరుసుందరీ చ. గణాధీశమీశానసూనుంతమీడే స్ఫురం నిష్ఠురాలోల పింగచితారం కృపా కోమలోదార లీలావతారం కళాబిందు గంగీ తేయోగి వర్య గణాధీశమీశానసూనుంతమీ యమేకాచరం నిర్మలం నిర్వికల్పం గుణాతీతమానందమాకారసుం పరం పారమోంకా మానాయ గర్భం వదంతి ప్రగల్భం పురాణం తమీడే చిదానంద సాంద్రాయ శాంతాయ తు నమో విశ్వకర్త్రే చ కర్త్రే చ తు నమో నందలీలాయ కైవల్యభాసే నమో విశ్వబీజ ప్రసీదేశసుం ఇమం సుస్తవం ప్రాతరుత్థాయ పటే జస్తు మర్చో లభే సర్వకామ గణేశ ప్రసాదే సిద్ధ్యంతి వాచో గణేశ విభో దుర్లభం కిం ప్రసన్నే. శంకరాచార్యవర్యాయ యతిరాజయతే నమః. శివశక్తాయుతో యది భవతి శక్త ప్రభవితుం న చేదేవం దేవో న ఖలు కుశల స్పందితుమపి అతస్త్వ ప్రణంతుం స్తోతుం వా కథమకృత పుణ్య ప్రభవతి తనీయాన్ సంపాసుం తవ చరణ పంకేరుగభవం విరించి సంచిన్వన్ విరచయతి లోకాన వికలం వగచేనం శౌరిః కథమపి సహస్రేణ శిరసాం హరసంక్షుభ్యైనం భజతి భసితో ధూళన విధిన్ అవిద్యానామంత తిమిరమిగిరద్వీపనగరీ జడానాం చైతన్య స్తవకమకరంద శృతిఝరీ దరిద్రాణ మణిగుణనికా జన్మ జలధం నిమగ్నానాదంశ మురరిపువరాగస్య భవతి త్వదన్యపాణిభ్య అభయవరదో దైవతగణగ త్వమేకా నైవాసి ప్రకటితవరాభి చ వినయం భయాత్రాతుం దాతుం పరమపి చ వాంఛా సమధికం శరణ్యే లోకానాం తవ హి చరణావేవ నిపుణం హరిస్తామారాజ ప్రణత జన సౌభాగ్య జననీ పురాణారీ భూత్వ పురరిపుమపి క్షోభమనయం స్వరోపి త్వానత్వ రతినయనలేహే నవపుషా మునీనామప్యంత ప్రభవతి హి మోఘాయ మగతాం ధనుపౌష్పం మధుకరమయే పంచవిశిఖా వసంత సామంతో మలయ మరుదాయోధనరథగ తదాపేకస హిమగిరిసుతే కామపి కృపా అపాంగాతే లబ్ధ జగదిదమనంగో విజయతే కనకాంచీ కరికలభ కుంభస్తననత పరీక్షీణమజే పరిణత శరశ్చందవదనా ధనుర్బాణం శుణిమపి దధానా కరతనై పురస్తాదస్తాన పురమధితురాగో పురుషికా సుయాసిన్ సురవిటపి వాటి పరివృతే మణిదీపే నీపో పవనవతి చింతామణి గృహే శివాకారే వంచే పరమశివ పర్యంక నిలయాం. भजन्ति त्वां धन्य कतिचन चिदानन्दलहरीं मयि मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरगसि पत्या विहरसे सुधाधारासारे चरणयुगलान्तर्विगलितै प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमत्युष्टवलयं स्वमात्मानं श्रुत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठे सुमयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकणाशत्रिवलया त्रिरेकाभिः सार्धं तव शरणकोणपरिणता त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुप्य अमरललनायान्ति मनसा तपोभिर्दुष्प्रापमपि गिरिशसायुज्यपदवीं नरं वर्षीयांसं नयनविरसं नर्मसुजनं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीमन्द कुचकलसविस्रस्तसिचया हठात् त्रुट्यत्काञ्चो विगलितदुकूला युवतया चितौ षट्पञ्चाशत् विसमधिकपञ्चाशदुदके हुतासे द्वाषष्टि चतुरधिकपञ्चाशदनिले दिवि द्विषष्टिंशत् मनसि च चतुष्षष्टिरिति ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना सुप्ता शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरा सकृन्नत्वा नत्वा कथमिव सतां सन्निधत्ते मधुक्षीरद्राक्षा मधुरि मधुरीणा फणितयः कवीन्द्राणां चेत कमलवनबाला तपरुचिं भजन्ते ये सन्त कतिचिदरुणामेव भवतिं विरिञ्चि प्रेयश्च तरुणतरशृङ्गारनगरी गभीराभिर्वाभिः विदधति सतारञ्जनममि सवित्रीभिः शशिमणिशिलाभङ्गरुचिभिः वसिन्याद्याभिस्त सगजननि सञ्चिन्तयति य सकर्ता भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरै तनुच्छायाभिस्तरुणतरणि श्रीसरणिभिः दिवं सर्वामूर्वि अरुणिमणिमग्ना स्मरति भवञ्च वनकरिणशालीननयना सगोर्वशवश गति गति न गीर्वाणगणिका मुखं बिन्दुं कुचयुगमदस्तश्च तदधो हरार्थं जायेजो हरमहिषिते मन्मथकलां ससज्जस नयति वनिता इच्छति लघु त्रिलोकीमप्यासु भ्रमयति रविदुस्तनयुगां किरन्तीमङ्गे। किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां शमयति शकुन्दाधिप इव जरपृष्टा दृष्टा सुखयति सुधाधारशिरय तपन शशि वैश्वानरमयि निषण्णाशन्नामप्युपरि कमलानां तव कलां मगापद्माटौ मृदितमनमायेन मनसा महान्तं सन्तो दधति मरमाग्लादलहरीं भवानी तं मयि वितर दृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति य तदैव दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया वृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो परमपि शङ्के भृतमभुं यदेतत्त्व सत्सूते हरिरवतिरुद्धक्षपयते तिरस्कुर्वन्नेत स्वमपि वपुरीश स्थिरयति सदा पूर्व सर्व तदिदमनुगृह्णाति च शिव तवाज्ञामालम्ब चलचलितयो भूलतिकयो त्रयाणां त्रिगुणजनितानां तव शिवे भवे पूजा पूजा तव चरणयो या विरचिता तदा गीता वगनमणिपीठस्य निकटे स्थितागे देशस्य व्रजति गरिराप्नोति विरतिं विनाशं भजति धनदो याति निधनं वितन्द्रिमाघेति विततिरपि सम्मीलितदृशा महासंवारेऽस्मिन् विहरति पतिः परसौ जपो जल्प सकलमपि मुद्रा विरचना गतिप्रदक्षिण्य क्रमणमसनाजाहुतिविधिः प्रणाम सुखमखिलमात्मार्पणदृशा सपर्यापर्याय तव भवतु यन्मे विलसितं सुदामप्यासा प्रतिभयजरा मृत्युहरिणी विपद्यं ते विश्वे विधिशतमखाजादिविशदः कराळं यश्च कबलितवत कालकलना न शम्भो सम्मूलं तव जननि ताटङ्कमहिमा किरीटं वै परिगरपुर कैटभभिदः कठोरे कोटीरे कलसि जहि जम्भारिमकुटं प्रणाम्रेषेते प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोति विजयते स्वदेगो गृणिभिरणिमाजाभिरभितो निषेवे निचेत्वाम् अगमिति सदा भावयति यं किमाश्चर्यं त्रिनयन समृद्धिं तृणयतो महासंवर्ताग्नि विरचयति नीराजनविधिं चतुष्षष्ठातं सकलमति सन्धाय भुवनं। स्थितस्ततः सिद्धि प्रसव परतन्त्रै पशुपतिः पुनस्तन्निभन्तात् अखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरनिधं शिवशक्ति काम क्षितिरधरवि शीतकिरणा स्वरोगं सशक्र तदनु च परामारहरयम् अमी शिशुभिरविसानेषु घटिता भजन्ते वन्दासे तव जननि नामावयवतां स्मरण्यो तितयमिदमादौ तव मनो निधायैके नीचे निरवधि महाभोगरसिका भजन् निबद्धा च वलया शिवाग्नौ जुगन्त सुरभिकृतधारामुदिशतै शरीरन्तं शशिमिगिरवक्षोरुगयुगं तवात्मानं मन्ये भवति न आत्मा मन अतः शेषसे जयमुभय साधारणतया स्थितः सम्बन्धो वा समरसपरानन्दपरयो मनस्तो मरुदसि मरुत्सारधिरसि त्वमापस्तं भूमि त्वयि परिणताया नहि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवतिभावेन विवृते तवाज्ञाचक्र तपनशशि यमाराजान् रविशशि शुचीनामविषये निरालोके लोके निवसति हि बालोकभुवने विशुद्धौ ते स्फटिकविशदं व्योमजनकं शिवं सेवे देवी अपि शिवसमानव्यवसितां ययो काञ्चायां शशिकिरणसारूप्यसरन् विधूतां तद्भान्त विलसति चकोरीव जगति समुन्मील कमलमकरन्दैकरसिकं भजेगं सद्दन्दं किमपि महता मानसचरं यदालापदष्ट दशगुणितविद्यापरिणतिः यदा दत्ते दोष गुणमखिलमद्भय इव तव साधि भूतवगमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके अगति महति ललिते दयाद्राया दृष्टि शिशिरमुपचारं रचयति निर्यत्वन्तं शक्या तिमिरपरिपन्थे स्फुरणया स्फुरन्नानारत्न भरणपरिणतेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन् हरमिहिरदत्तं त्रिभुवनं 40 కాపుదామా? లాస్ట్ వన్ తర్వాత ఆరింటికి వెళ్ళిపోతాను. లాస్ట్ లాస్ట్ పదే చేసుకోవాలి. లాస్ట్ మీరు పతి పార్వతి నిజ నితంబాదాచీజ త్వయి గరణరూపేణ నిదధే అతస్తే విస్తీర్ణో గురురయమశేషాం వసుమతి నితంబాధార తగయతి లఘుత్వం నయతి చ. रवीन्द्राणाशुण्ड कनककदलीकाण्डपटली उभाभ्यामूरुभ्य उभयमपि निर्जिच्छ भवति सुवृत्ताभ्यां पञ्चु प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरे कुम्भद्वयमपि पराजेतुं रुद्र द्विगुणशरगर्भो गिरिसुते निषङ्गे जङ्घे ते विषमसिको बाढमकृत यदग्रे दृश्यन्ते दशशरफलापादयुगली नखाग्रच्छद्मान पुरमकुटशाणैकनिशित सुतीनामु ददति तव यौशेखरतया ममापेतो माता शिरसि दयया देहि चरणो ययोपाजपाद पशुपतिजटा जूटतटिनी ययोलाक्षलक्ष्मी अरुणघरिचूडामणिरुचि नमो वाकं ब्रूम नयनरमणीयाय पदयो तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयचर्चं यदपिघनिवाय स्पृगयते पशूनामीशान प्रमदवनकङ्केणितरवे मृषा कृत्वा करमदवैलक्षणमिदं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिग्वाणे किलिकिलितमीशानरिपुणा नियानिगं हिमगिरिनिवासैकचतुरौ निशाया निद्राणं निशिचरमभागे च विशदौ वरलक्ष्मीपात्रं श्रियमति सुजन्तौ समयिनां सरोजं तत्पादौ जननि जयत चित्तमिह किं वदन्ते प्रपदमपदं देवि विपदां कथं सद्भि कठिनकमटीकर्परतुलां कथं वा पाणिभ्य उभयमनकाले पुरभिदा यदा दायान्यस्तं दुषदि दयमानेन मनसं न कैनागस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणं फलानि किसलयकराग्रेण ददतां दयान्येभ्यो ददां श्रियमनिशमग्नाय ददतो ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीतस्ते खेलं भवनकलकं सा न जगति अतस्तेषां चरादाचाक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं गृहिण गृहिणीश्वरभूतः स्वच्छाया कपटघटितप्रच्छदपटग तदीयानां भासा प्रतिफलनरागारुणतया शरीरे शृङ्गारो रस इव दृशान्दोधिकुतुकम् अराळकेशेषु प्रकृतिसरळमन्दघसिते शिरीषाभाचित्रे दुषदुफलशोभाकुचतटे वृषन्तन्वी मध्ये मधुरुरसि रोगविषये जगत्रातुं शम्भो जयति करुणा काचिदरुणा कलङ्कङ्क रजनिकरबिम्बं जलमयं कलाभयकर्पूर। कर्पूरै मरकतकरण्डं निगृहीतं लोभेन तवतिभूषं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुराराधेरन्त पुरमपि ततः स्वच्छरणयो सपर्या मर्याद तरलकरणानामसुलभ तदा गेते नीत शतमुखमुख सिद्धिमतुलां तव द्वारोपान्त स्थितिभिरणिमाजाभिगमर कलत्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिकैरपि धनै मगादेवं तव सति सती नाम चरमे कुजाभ्यामासङ्ग कुरवकतरोरप्यसुलभ गिरामागूर्धे द्रुहिण गृहिणी मागमविदो हरे पत्नीं पद्मा हरसगचरीमद्रितनयां तुरीयागा दुरधिगमनिसीममहिमा महामाया विषं भ्रमयसि परब्रह्ममहिषी कदा काले माता कथय कलितालक्तकरसं पिबेयं बीजादि तव चरणनिर्णे जनजनं प्रकृचां अपि च कविता कारणतया यथा दत्ते वाणी मुखकमलताम्बूलरसतां सरस्वच्चार विधिगरि सपत्नो विहरते रते पातिव्रजं शिथिलयति रम्येण वपुषा चिरञ्जीवन् चपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसन्तद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूते छन्दोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननिवाचा स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननिवाचा स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननिवाचा स्तुतिरियम्। कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपक फलाभ्यां भक्तेषु प्रकटित फलाभ्यां भवतु मे शिवाभ्यामस्तोकत्रिभुवन शिवाभ्यां हृदि पुनः भवाभ्यामानन्दस्फुरतनु भवाभ्यां गतिरियम् गलन्ति शम्भो त्वचरितसरित किल्बिषरजो दलन्ति धीकुल्यसरणिषु पतन्ति विजयतं दिशन्ति संसारभ्रमण परितापोपशमनं वसन्ति मच्छेतो क्रतुभुवि शिवानन्दनगरी त्रैवेद्यं भृजं त्रिपुरगरमाजं त्रिनयनं जटाभारोदारं जलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे. గురు పౌర్ణమి రోజున ఇక్కడ ఇలా చేసుకుంటున్నాం కదా. గురువుల యొక్క విశేషమైన గొప్పతనాలు చెప్పుకోవాలంటే ఒక్క చిన్న ఉదాహరణ చెప్తాను. జగద్గురువుల దగ్గరికి ఒక డాక్టర్ గారు వచ్చారట. ఆయన చాలా పెద్దగా ఒక హాస్పిటల్ కట్టుకున్నారు, చాలా పెద్ద హాస్పిటల్. అందులో మంచి మల్టీ స్పెషాలిటీగా కట్టుకొని చాలా బాగా చేయాలన్న ఉద్దేశంతో జగద్గురువులు అంతకుముందు నుంచి కూడా జగద్గురువుల యొక్క శిష్యులు వారు. అయితే వారు వచ్చి అడిగారట గురువు గారిని, నా హాస్పిటల్ని చాలా పెద్దగా పోవాలండి, చాలా బాగా నడవాలి హాస్పిటలు, ఇంత అంత కాదు అందరిలోనూ పేరు రావాలి మా హాస్పిటల్కి అన్నారట. గురువులు ఒక్కసారి ఆలోచించారట. అది భారతీతీర్థ మహాస్వామి వారి, ఇది నిజంగా జరిగినది. అయితే ఆలోచించిన తర్వాత, ఏమయ్యా నీ హాస్పిటల్ పోవాలి, నీ హాస్పిటల్ బాగా రావాలి అంటే నా ఉన్న శిష్యులకి ఇక్కడ ఉన్న జనాలని సర్వే జనా సుఖినోభవంతం చెప్తున్నానే నేను వచ్చి, అలాంటప్పుడు వాళ్ళందరికీ రోగాలు రావాలా? వాళ్ళకి రోగాలు వస్తే కదా నీ హాస్పిటల్ బాగా వస్తుంది. సరే నువ్వు నొచ్చుకోకుండా వాళ్ళు కూడా కష్టపడకుండా ఎవరైతే కర్మతో రోగాలతో బాధపడుతున్నారో వారు మాత్రమే నీ దగ్గరికి వచ్చి వాళ్ళు బాగా బాగుపడి అనారోగ్యాన్ని పోగొట్టుకొని వాళ్ళు బయటికి రావాలి అని దీవిస్తున్నాను అన్నారట. ఇది గురువుల యొక్క గొప్పతనం. సరే, దక్షిణామూర్తి స్తోత్రాన్ని చదువు. వ్యాస మహర్షి స్తోత్రం. వ్యాసం వసిష్ఠనప్తారం శక్తే పౌత్రమకల్మషం పరాశరాత్మజం వందే సుఖతాతం తపోనిధిం. వ్యాసాయ విష్ణురూపాయ వ్యాసరూపాయ విష్ణవే నమో why బ్రహ్మనిధయే వాసిష్ఠాయ నమో నమః. కృష్ణద్వైపాయనం వ్యాసం సర్వలోకహితే రతం వేదాబ్జభాస్కరం వందే శమాదినిలయం మునిం. వేదవ్యాసం స్వాత్మరూపం సత్యసంధం పరాయణం శాంతం జితేంద్రియ క్రోధం సశిష్యం ప్రణమామ్యహం. చతుర్వదనో బ్రహ్మ ద్విబాహురపరో హరిః అపాలలోచన శంభు భగవాన్ బాదరాయణః. శంకరం శంకరాచార్యం కేశవం బాదరాయణం సూత్రభాష్య కృతౌ వందే భగవంతో పునః పునః. బ్రహ్మసూత్రకృతే తస్మై వేదవ్యాసాయ వేదసే జ్ఞానశక్త్యవతారాయ నమో భగవతే హరే. వ్యాస సమస్తధర్మాణాం మునిరేడితః చిరంజీవి దీర్ఘమాయు దదాతు జటిలో మమ. ప్రజ్ఞాబలేన తపసా చతుర్వేద విభాజకః కృష్ణద్వైపాయనో యశ్చ తస్మై శ్రీ గురవే నమః. జటాధరస్తపోనిష్ఠ శుద్ధయోగో జితేంద్రియ కృష్ణాజినధర కృష్ణ తస్మై శ్రీ గురవే నమః. భారతశ్చ విధాతా చ ద్వితీయ ఇవ యోగర్హి హరిభక్తిపరో యశ్చ తస్మై శ్రీ గురవే నమః. జయతి పరాశరసూను సత్యవతి హృదయనందనో వ్యాసః యశ్చాస్య కమలగలితం భారత అమృతం జగత్పతి. విభాగ విధాత్రే విమలాయ బ్రహ్మణే నమో విశ్వదృశే సకలధృతిహేతు సాధన సూత్రసృజే సత్యవచ్చభివ్యక్తిమతే వేదాంత వాక్య కుసుమాని సమానుచారు జగద్దండ సూచని చయేన మనోహరేణ మోక్షాభిలోకహిత కామనయా మునిర్యగ తం బాదరాయణామహం ప్రణమామి భక్త్యా. మీరు వస్తారమ్మా ఇటు? దృశ్యమాన నగరీ తుల్యం నిజాంతర్గతం పశ్చన్నాత్మని మాయయా బహిర్వో భూతం యథా నిద్రయా యచ్చాత్కా కురుతే ప్రబోధ సమయే స్వాత్మానమేవాద్వయం తస్మై శ్రీ గురుమూర్తయే నమ ఇదం శ్రీ దక్షిణామూర్తయే. బీజశ్చాంతరివాంకురో జగదిదం ప్రాగ్నిర్వికల్పం పునః. मायाकल्पितदेशकालकलना वैचित्रचित्रीकृतं मायावीव विजृम्भयच्चपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसल्कल्पार्धकं भासते साक्षात् तत्त्वमसीति वेदवसस यो बोधयच्चाश्रितान्। यत्साक्षात्करणा भवेन पुनरावृत्तिभवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। नानाछिद्रघटोदरस्थितमहादीप प्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभास्ये समस्तं जगत्। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। देहं प्राणमपीन्द्रयान्नपि चलां बुद्धिं च शून्यं विदुः श्रीबालान्धजडोपास्महमिति भ्रान्तभृशं वादिनः। मायाशक्तिविलासकल्पितमहाव्यामो संहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। राहुर्ग्रस्तदिवाकरेन्दुसदृशो माया समाच्छादना सन्मात्रकरणोपसंहरणतो यो भूसुषुप्तः पुमान्। प्रागस्वाप्समिति प्रबोधसमये यः प्रच विज्ञायते तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बाल्यादिष्वपि जाग्रदादिषु तदा सर्वास्वस्थास्वपि व्यावृत्ता स्वनुवर्तमानमगमिच्छन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। विश्वं पश्यति कारकारणतया संसामि सम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्र्यादात्मना भेदतः। स्वप्ने जाग्रति वा य एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। भूरंभाश्च निलो निलोम्बरमगर्नादो हिमांशु पुमान् इच्छाभाति चराचरात्मकमिदं यस्यैवमुच्चष्टकं नान्यत्किञ्चन विद्यते विमृशतं यस्मात् स्वरस्वाधिभो। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। सर्वत्वत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन् स्तवे तेनास्य श्रवणात्तदर्थमनन ध्यानाच्च सङ्कीर्तनं सर्वात्मत्वमहाविभूतिसहितं साधीश्वरत्वं सतः सिद्ध्येत्मनुरुष्टदा परिणतम् ऐश्वर्यमव्यागतम्। पुत्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राज्यद पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववारासिनि सागराभ्यां दौर्भाग्यरावाम्बुदमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां। వేరుగా పాడేస్తున్నా, మీరు పాడేయండి. అయితే మీరు వేరుగా పాడుతున్నారు, మీరు పాడేయండి. వీళ్ళని పాడైపోతుంది, పాడేయండి. नमो नमः नृपालिमौली व्रजरत्नकान्ति सरिद्विराजस्य जसत्कन्याभ्यां नुपत्पदाभ्यां। नतलोकपन्थे नमो नमः श्री गुरुपादुकाभ्यां पापान्धकारकपरम्पराभ्यां तापत्रयागीन्दखगेश्वराभ्यां जाज्ञाब्धिसंशोचन गाढवाभ्यां नमो नमः श्री गुरुपादुकाभ्यां शमादिषड्प्रदवैभवाभ्यां समाधिदानाव्रतदीक्षिताभ्यां रमाधवाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वार्चापराणमखिलेश्वराभ्यां स्वागासगाया च धुरन्धराभ्यां स्वान्ताच्च भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। బాలకృష్ణాష్టకం పాడి జగన్నాథాష్టకం పాడి వెళ్ళిపోతాం. బాలకృష్ణాష్టకం లీలయా కుచేలమాలి పౌలితమనస్తుంది చూడండి. ఆ తర్వాత జగన్నాథాష్టకం. లీలయా కుచేలమౌలిపాలితం కృపాకరం నీల నీలమింద్ర నీల నీలకాంతి మోహనం బాలనీల చారు కోమలాలకం విలాసకం గోపాల బాల చార చోర బాలకృష్ణమాశ్రయే ఇందుకుంద మందగాసమిందిరాధరాధరం నందగోపనందనం సనందనాదివందితం నందగోధనం సురారిమర్దనం సమస్తగోపాలబాలజాలచో బాలకృష్ణమాశ్రయే వారిహారగీరచారుకీర్తితం విరాజితం ద్వారకావిహారమంబుజారి సూర్యలోచనం భూరి మేరుధీరమాదికారణం సుసేవ్య గోపాల బాల జారచోర బాలకృష్ణమాశ్రయే శేషభోగసాయినం విశేషభూషణోజ్వలం పోషమానకింకిణీ విభీషణాదిపోషణం శోషణాకృతాంబురిం విభీషణాచితపదం గోపాల బాల జారచోర బాలకృష్ణమాశ్రయే పండితాఖిలస్తుతం పుండరీకభాస్వరం కుండలప్రభాసమానతుండగండమండలం పుండరీకసన్నుతం జగన్నుతం మనోజ్ఞకం గోపాల బాల జారచోర బాలకృష్ణమాశ్రయే ఆంజనేయ ముఖ్యపాల వానరేంద్ర కుంతనం కుంజరారి భంజనం నిరంజనం శుభాకరం మంజుకంజపత్రనేత్రరాజితం విరాజితం గోపాల జారచోర బాలకృష్ణమాశ్రయే రామణీయ యజ్ఞధామ భామినీ వరప్రదం మనోహరం గుణాభిరామ ఉన్నతోన్నతం గురుం సామగాన వేణునాదలోలమజ్జితాస్తకం గోపాల బాల జారచోర బాలకృష్ణమాశ్రయే రంగదింధిరాంగమంగళాంగ సూర్యవాసద సంగద సురోత్తమాంగ భంగక ప్రదాయకం తుంగభైరవాభిరామ మంగళామృతం సదా గోపాల బాల చారచోర బాలకృష్ణమాశ్రయే బాలకృష్ణ పుణ్యనామ లాలితం సుభాషకం. ये पठन्ति सात्विकोत्तमा सदा मुदाच्युतं राजमानपुत्रसम्पदादिशोभनानि ते साधयन्ति विष्णुलोकमव्ययं नराशरे। राजमानपुत्रसम्पदादिशोभनानि ते साधयन्ति विष्णुलोकमव्ययं नराश्यते। राजमानपुत्रसम्पदादिशोभनानि ते साधयन्ति विष्णुलोकमव्ययं पराश्यते। శంకరాచార్య విరచిత గోపాల బాల అష్టకం సమాప్తం. జగన్నాథ అష్టకం. శంకర భగవత్పాద స్తుతి ముదాకరేణ పుస్తకం అంటుంది చూడండి. శంకరాచార్య వారు ఉంటుంది. మీకు మీ అందరికీ కూడా పెట్టానమ్మా, నేను పోస్ట్ చేశాను మొత్తం. ముదాకరేణ పుస్తకం దధానమీశరూపిణం తదా పరేణ ముద్రికా నమత్తమో వినాశినం కుసుంపవాససావృతం విభూతిభాసిపాలకం నతాగణాసనే రతం నమామి శంకరం గురుం పరాశరాత్మజప్రియం పవిత్రితక్షమాతలం పురాణసారవేదినం సనందనాదిసేవితం ప్రసన్నవక్త్రపంకజం ప్రపన్నలోకరక్షకం ప్రకాశితాద్వితీయతత్వమాశ్రయామి దేశికం సుధాం సుశేఖరార్చకం సుధీరశేఖపాదుకం సుతాదిమోఘనాశకం సుశాంతిదాంతిదాయకం సమస్తవేదపారకం సహస్రసూర్యభాసురం సమాహితాఖిలేంద్రియం సదా భజామి శంకరం యమీంద్రచక్రవర్తినం యమాదియోగవేదినం యథాతత్వబోధకం యమాతకాత్మజాచకం యమేవ ముక్తికాంక్షయా సమాసయంతి సత్యం నమామ్యహం సదా గురుం తమేవ శంకరాభిదం స్వబంది తట విపిన సంగీత కరవు ముదాభిరీనారీ వదన కమల స్వాద మధుప రమా శంభో బ్రహ్మ పరపతి గణేశాజిత పదో జగన్నాథ స్వామి నయన పథగామి భవతు మే భుజే సౌర్యే వేణుం శిరసి సికిపించం కటితటే దుకూలం నేత్రాతే సగచర కటాచం విదధతే సదా శ్రీమద్బృందావన లీలా పరిచయో జగన్నాథ స్వామి నయన పదగామి భవతు మే మహాబోధే స్థిరే కనక రుచిరే నీలశిఖరే వసంప్రసాదాంత సగజ బలభద్రేణ బలిన సుభద్రామధ్యస్థ సకల సురసేవావసరతో జగన్నాథ స్వామి నయన పథగామి భవతు మే కృపా పారవార సజల జలద శ్రేణి రుచిరో రమావాణి రామ స్ఫురదమల భంగే మృగముఖ సురేంద్రేర రాజ శృతిగణ శిఖా గీత చరితో జగన్నాథ స్వామి నయన పథగామి భవతు మే రథారూఢో గచ్చన్ పదిమిళిత భూదేవ పటలే స్తుతి ప్రాదుర్భావం ప్రతిపదముపకన్యసదయ దయా సింధు బంధు సకల జగత సింధు సుదయ జగన్నాథ స్వామి నయన పదగామి భవతు పరబ్రహ్మాభీడ. कुवलयदलोत्फुल्लनयनो निवासी नीलाद्रौ निहितचरणोऽनन्तशिरसि रसानन्दो राधा सरसवपुरालिङ्गनसखो जगन्नाथ स्वामी नयनपथगामी भवतु मे न वै याचे राजन्न कनकमाणिक्यवैभवं नयाचेघं रम्या निखिलजनकाम्यां वरवधुं सदा काले काले प्रमदपतिना गीतचरितो जगन्नाथ स्वामी नयनपथगामी भवतु मे हरतं संसारं धुततरमसारं सुरपते हरतं पापानं विदधिमपरा यादवपते अगोदीनो नाथे निहितचरणे निश्चितफलं जगन्नाथ स्वामी नयनपथगामी भवतु मे. इति श्रीपरमहंसपरिव्राजकाचार्य गोविन्दभगवत्पाद्यशिष्यस्य श्रीमत्शङ्करभगवत्पादविरचित जगन्नाथाष्टकम्. राम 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 राम. गणेश शरणं शरणं गणेश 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 गणेश शरणं गणेश गणेश शरणं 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 शरणं गणेश शरणं गणेश शरणं गणेश शरणं गणेश शरणं गणेश. विघ्न विनायक मूर्तिके. नायक पाहि गजानन दीनावना पाहि गजानन दीनावना सिन्दूरवदना श्रितजनपालना सिन्दूरवदना श्रितजनपालना पाहि गजानन दीनावना पाहि गजानन दीनावना अम्बिकतनया अमराधीश्वर अम्बिकतनया अमराधीश्वर अगणित गुणगण आनन्ददायक अगणित गुणगण आनन्ददायक पाहि गजानन दीनावना पाहि गजानन दीनावना पाहि गजानन दीनावना। गणेश महाराज की जय। मङ्गलचरणे मङ्गलवदने मङ्गलदायिनि कामाक्षी मङ्गलचरणे मङ्गलवदने मङ्गलदायिनि कामाक्षी गुरुगुहजननी कुरु कल्याणं कुञ्जरि जननी कामाक्षी गुरुगुहजननी कुरु कल्याणं कुञ्जरि जननी कामाक्षी हिमगिरितनये मम हृदि निलये सज्जन सदये कामाक्षी हिमगिरितनये मम हृदि निलये सज्जन सदये कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी गृहनुत चरणे गृहनुत नव नव भवते कामाक्षी गृहनुत चरणे गृहनुत दायिनि नव नव भवते कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी शिवमुखविनुते भवसुखदायिनि नव नव भवते कामाक्षी शिवमुखविनुते भवसुखदायिनि नव नव भवते कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी भक्तसुमानसतापविनाशिनि मङ्गलदायिनि कामाक्षी भक्तसुमानसतापविनाशिनि मङ्गलदायिनि कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी केनोपनिषद्वाक्यविनोदिनि देवि पराशक्ति कामाक्षी केनोपनिषद्वाक्यविनोदिनि देवि पराशक्ति कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी गुरुगुहजननी गुरुकल्याणं कुञ्जरि जननी कामाक्षी परशिवजाये वरमुनिभावे अखिलाण्डेश्वरि कामाक्षी परशिवजाये वरमुनिभावे अखिलाण्डेश्वरि कामाक्षी। गुरुगुह जननी कुरु कल्याणं कुञ्जरि जननी कामाक्षी गुरुगुह जननी कुरु कल्याणं कुञ्जरि जननी कामाक्षी हरिद्रामण्डलवासिनि नित्य मङ्गलदायिनि कामाक्षी हरिद्रामण्डलवासिनि नित्य मङ्गलदायिनि कामाक्षी गुरुगुह जननी कुरु कल्याण कुञ्जरि जननी कामाक्षी गुरुगुह जननी कुरु कल्याण कुञ्जरि जननी कामाक्षी गुरुगुह जननी कुरु कल्याण कुञ्जरि जननी कामाक्षी. शङ्करी परमेश्वरि शशिशेखरी अम्ब शङ्करी परमेश्वरी शशिशेखरी अम्बा सर्वेश्वरि जगदीश्वरि माहेश्वरी अम्ब सर्वेश्वरी जगदीश्वरी माहेश्वरी अम्बा सुन्दरी गुणमञ्जरी शिवशङ्करी अम्बा सुन्दरी गुणमञ्जरी शिवशङ्करी अम्बा कादम्बरी शाकाम्बरी हरिसोदरी अम्ब कादम्बरी शाकाम्बरी हरिसोदरी अम्बा शङ्करी परमेश्वरी शशिशेखरी अम्ब शङ्करी परमेश्वरी शशिशेखरी अम्बा सर्वेश्वरी जगदीश्वरी माहेश्वरी अम्ब सर्वेश्वरी जगदीश्वरी माहेश्वरी अम्बा सुन्दरी गुणमञ्जरी शिवशङ्करी अम्ब सुन्दरी गुणमञ्जरी शिवशङ्करी अम्बा कादम्बरी शाकाम्बरी हरिसोदरी अम्ब कादम्बरी शाकाम्बरी हरिसोदरी अम्बा शङ्करी परमेश्वरी शशिशेखरी अम्बा. ఆదిపరాశక్తికి హే మురళీ శ్రీధరా రాధే కృష్ణ రాధే శ్యామ్ हे मुरली श्रीधरा राधे कृष्ण राधे श्याम హే మురళీ శ్రీధరా రాధే కృష్ణ రాధే శ్యామ్ हे मुरली श्रीधरा राधे कृष्ण राधे श्याम కేశవ మాధవ యాదవ నందన రాధే కృష్ణ రాధే శ్యామ్ केशव माधव यादव नन्दन राधे कृष्ण राधे श्याम కేశవ మాధవ యాదవ నందన రాధే కృష్ణ రాధే శ్యామ్ केशव माधव यादव नन्दन राधे कृष्ण राधे श्याम నందనందన రాధే శ్యామ్ నవనీత చోర రాధే శ్యామ్ नन्द नन्दन राधे श्याम नवनीत चोरा राधे श्याम నందనందన రాధే శ్యామ్ నవనీత చోర రాధే శ్యామ్ नन्दन नन्दन राधे श्याम नवनीत चोरा राधे श्याम కేశవ మాధవ యాదవ నందన రాధే కృష్ణ రాధే శ్యామ్ केशव माधव यादव नन्दन राधे कृष्ण राधे श्याम కేశవ మాధవ యాదవ నందన రాధే కృష్ణ రాధే శ్యామ్ केशव माधव यादव नन्दन राधे कृष्ण राधे श्याम హే మురళీ శ్రీధర రాధే కృష్ణ రాధే శ్యామ్. हे मुरली श्रीधरा राधे कृष्ण राधे श्याम। केशव माधव यादव नंदन राधे कृष्ण राधे श्याम। केशव माधव यादव नंदन राधे कृष्ण राधे श्याम। नंद नंदन राधे श्याम नवनीत चोर राधे श्याम। नंद नंदन राधे श्याम नवनीत चोरा राधे श्याम। केशव माधव यादव नंदन राधे कृष्ण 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 राधे श्याम। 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 ॐ गुरुनादा जय गुरुनादा। ॐ गुरुनाथा जय गुरुनाथा। ॐ गुरुनादा जय गुरुनादा। जय गुरुनाथा। जय गुरुनादा मम गुरुनादा। जय गुरुनाथा मम गुरुनाथा। जय गुरुनादा मम गुरुनादा। जय गुरुनाथा मम गुरुनाथा। मम गुरुनादा सद्गुरुनादा। मम गुरुनाथा सद्गुरुनाथा। मम गुरुनादा सद्गुरुनादा। मम गुरुनाथा सद्गुरुनाथा। गुरुनाथा जय गुरुनाथा। सद्गुरुनाथा जय गुरुनाथा। सद्गुरुनाथा जय गुरुनाथा। सद्गुरुनाथा जय गुरुनाथा। ॐ गुरुनाथा मम गुरुनाथा। ॐ गुरुनाथा जय गुरुनाथा जय गुरुनाथा मम गुरुनाथा। जय गुरुनाथा मम गुरुनाथा। मम गुरुनाथा सद्गुरुनाथा। मम गुरुनाथा सद्गुरुनाथा। सद्गुरुनाथा जय गुरुनाथा। सद्गुरुनाथा जय गुरुनाथा। ॐ गुरुनाथा जय गुरुनाथा। सद्गुरुनाथ महाराज की जय। రామ నమో। రామ నమో। రాముడి పక్షం ఉన్న వాళ్ళందరూ ఇటు, కృష్ణుని పక్షం ఉన్న వాళ్ళందరూ అటు. రామ నమో రామ నమో రామ నమో సీతా రామ నమో। కృష్ణ నమో కృష్ణ నమో కృష్ణ నమో రాధా కృష్ణ నమో। రామ నమో రామ నమో రామ నమో సీతా రామ నమో। కృష్ణ నమో కృష్ణ నమో కృష్ణ నమో రాధా కృష్ణ నమో। అయోధ్యవాసి రామ నమో। గోకులవాసి కృష్ణ నమో। అయోధ్యవాసి రామ నమో। గోకులవాసి కృష్ణ నమో। రామ నమో రామ నమో రామ నమో సీతా రామ నమో। కృష్ణ నమో కృష్ణ నమో కృష్ణ నమో రాధా కృష్ణ నమో। దశరథ నందన రామ నమో। శివనందన కృష్ణ నమో। దశరథ నందన రామ నమో। వసుదేవ నందన కృష్ణ నమో। రామ నమో రామ నమో రామ నమో సీతా రామ నమో। కృష్ణ నమో కృష్ణ నమో కృష్ణ నమో రాధా కృష్ణ నమో। కౌసల్య నందన రామ నమో। देवकी नन्दन कृष्ण नमो। कौसल्या नन्दन राम नमो। देवकी नन्दन कृष्ण नमो। राम नमो राम नमो राम नमो सीता राम नमो। कृष्ण नमो कृष्ण नमो कृष्ण नमो राधा कृष्ण नमो। वाली मर्दन राम नमो। कालिङ्गनर्दन कृष्ण नमो। वाली मर्दन राम नमो। कालिङ्गनर्दन कृष्ण नमो। राम नमो राम नमो राम नमो सीता राम नमो। कृष्ण नमो कृष्ण नमो कृष्ण नमो राधा कृष्ण नमो। रावण मर्दन राम नमो। कंसनर्दन कृष्ण नमो। रावण मर्दन राम नमो। कंसमर्दन कृष्ण नमो। राम नमो राम नमो राम नमो सीता राम नमो। कृष्ण नमो कृष्ण नमो कृष्ण नमो राधा कृष्ण नमो। सीता वल्लभ राम नमो। राधा माधव कृष्ण नमो। सीता वल्लभ राम नमो। राधा माधव कृष्ण नमो। राम नमो राम नमो राम नमो सीता राम नमो। कृष्ण नमो कृष्ण नमो कृष्ण नमो राधा कृष्ण नमो। राम नमो राम नमो राम नमो सीता राम नमो। कृष्ण नमो कृष्ण नमो कृष्ण नमो राधा कृष्ण नमो। राम नमो राम नमो राम नमो सीता राम नमो। कृष्ण नमो कृष्ण नमो कृष्ण नमो राधा कृष्ण नमो। रामचंद्र महाराज की जय। राधे कृष्ण की जय। राधे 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 गोविंदा। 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 राधे गोविंदा राधे गोविंदा। वृंदावन चंदा। वृंदावन चंदा। अनाथ नाथ दीन बंधो राधे गोविंदा। अनाथ नाथ दीना बंधो राधे गोविंदा। राधे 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 गोविंदा। जय राधे गोविंदा। जय राधे गोविंदा। वृंदावन चंदा। वृंदावन नंदा। अनाथ नाथ दीन बंधो राधे गोविंदा। अनाथ नाथ दीना बंधो राधे गोविंदा। नंद कुमार नवनीत चोरा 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 राधे गोविंदा। जय राधे गोविंदा। जय राधे गोविंदा। वृंदावन चंदा। वृंदावन चंदा। अनाथ नाथ दीन बंधो राधे गोविंदा। अनाथ नाथ दीना बंधो राधे गोविंदा। यशोद बाला यदुकुल तिलक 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 राधे गोविंदा। जय राधे गोविंदा। जय राधे गोविंदा। वृंदावन चंदा। वृंदावन चंदा। अनाथ नाथ दीन बंधो राधे गोविंदा। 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 पाद शङ्कर गुरो शङ्कर गुरो जय शङ्कर गुरो शङ्कर भगवत्पाद शङ्कर गुरो शङ्कर गुरो जय शङ्कर गुरो शङ्कर भगवत्पाद शङ्कर गुरो शङ्कर गुरो शङ्कर गुरो शङ्कर भगवत्पाद शङ्कर गुरो अपार महिमा गुरुनाथा कृपा सागरा गुरुनाथा अपार महिमा गुरुनाथा कृपा सागरा गुरुनाथा गुरुनाथा जय गुरुनाथा सद्गुरुनाथा गुरुनाथा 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 सद्गुरुनाथा गुरुनाथा दीनदयाळो गुरुनाथा परिपूर्ण कृपाळो गुरुनाथा दीनदयाळो गुरुनाथा परिपूर्ण कृपाळो गुरुनाथा गुरुनाथा जय गुरुनाथा सद्गुरुनाथा गुरुनाथा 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 सद्गुरुनाथा गुरुनाथा शङ्कर गुरो जय शङ्कर गुरो शङ्कर भगवत्पाद शङ्कर गुरो शङ्कर गुरो जय शङ्कर गुरो शङ्कर भगवत्पाद शङ्कर गुरो शङ्कर गुरो शङ्कर गुरो शङ्कर भगवत्पाद शङ्कर गुरो शङ्कर भगवत्पाद शङ्कर गुरो शङ्कर भगवत्पाद शङ्कर गुरो। మధ్యమంలోకి మార్చు. शिवाय परमेश्वराय चन्द्रशेखराय नमो भावाय गुणसम्भवाय शिवताण्डवाय नमो शिवाय परमेश्वराय चन्द्रशेखराय नमो भवाय गुणसम्भवाय शिवताण्डवाय नमो शिवाय परमेश्वराय चन्द्रशेखराय नमो भवाय गुणसम्भवाय। सम्भवाय शिवताण्डवाय नमः। शिवाय परमेश्वराय चन्द्रशेखराय नमः। भवाय गुणसम्भवाय शिवताण्डवाय नमः। शिवाय परमेश्वराय चन्द्रशेखराय नमः। भवाय गुणसम्भवाय शिवताण्डवाय नमः। रुद्राय नाट्यमुद्राय वीरभद्राय नमः। ईशाय सर्वेशाय नागभूषणाय नमः। रुद्राय नाट्यमुद्राय वीरभद्राय नमः। ईशाय सर्वेशाय नागभूषणाय नमः। शिवाय परमेश्वराय चन्द्रशेखराय नमः। भवाय गुणसम्भवाय शिवताण्डवाय नमः। तेजाय दिव्यतेजाय विश्वभोजाय नमः। योगाय योगिश्रेष्ठाय योगदायकाय नमः। तेजाय दिव्यतेजाय विश्वभोजाय नमः। योगाय योगिश्रेष्ठाय योगदायकाय नमः। शिवाय परमेश्वराय चन्द्रशेखराय नमः। भवाय गुणसम्भवाय शिवताण्डवाय नमः। शिवाय परमेश्वराय चन्द्रशेखराय नमः। भवाय गुणसम्भवाय शिवताण्डवाय नमः। शिवाय परमेश्वराय चन्द्रशेखराय नमः। भवाय गुणसम्भवाय शिवताण्डवाय नमः। भवाय गुणसम्भवाय शिवताण्डवाय नमः। भवाय गुणसम्भवाय शिवताण्डवाय नमः। ఇది ఇంకొకటి ఉంది. वन्दे मङ्गलकारिणी वर्णालङ्कृतरागिणी चिन्मुद्राङ्कितहासिनी श्रीदुर्गे नमोऽस्तु ते। वन्दे मङ्गलकारिणी वर्णालङ्कृतरागिणी चिन्मुद्राङ्कितहासिनी श्रीदुर्गे नमोऽस्तु ते। नमोऽस्तु ते नमोऽस्तु ते श्रीदुर्गे नमोऽस्तु ते। नमोऽस्तु ते नमोऽस्तु ते। శ్రీ దుర్గే నమోస్తుతే. భవభయరోగహారిణి ఆనందామృతదాయిని కృపాకరి కాత్యాయిని శ్రీ దుర్గే నమోస్తుతే. భవభయరోగహారిణి ఆనందామృతదాయిని కృపాకరి కాత్యాయిని శ్రీ దుర్గే నమోస్తుతే. నమోస్తుతే నమోస్తుతే శ్రీ దుర్గే నమోస్తుతే. పదకవితా ప్రసాదిని సప్తస్వర విరాజిని నాదలయాత్మిక రూపిణి శ్రీ దుర్గే నమోస్తుతే. పదకవితా ప్రసాదిని సప్తస్వర విరాజిని నాదలయాత్మిక రూపిణి శ్రీ దుర్గే నమోస్తుతే. నమోస్తుతే నమోస్తుతే శ్రీ దుర్గే నమోస్తుతే. మహాశక్తి స్వరూపిణి మాయారూపధారిణి మారరంజనీ జననీ శ్రీ దుర్గే నమోస్తుతే. మహాశక్తి స్వరూపిణి మాయారూపధారిణి మారరంజనీ జననీ శ్రీ దుర్గే నమోస్తుతే. నమోస్తుతే నమోస్తుతే శ్రీ దుర్గే నమోస్తుతే. కలికల్మష వినాశిని బహుబాధా నివారిణి సకల సౌభాగ్యదాయిని శ్రీ దుర్గే నమోస్తుతే. కలికల్మష వినాశిని బహుబాధా నివారిణి సకల సౌభాగ్యదాయిని శ్రీ దుర్గే నమోస్తుతే. నమోస్తుతే నమోస్తుతే శ్రీ దుర్గే నమోస్తుతే. రత్నఖచిత సింహాసిని స్వర్ణాభరణ విభూషిణి ఇంద్రకీలాద్రివాసిని శ్రీ దుర్గే నమోస్తుతే. రత్నఖచిత సింహాసిని స్వర్ణాభరణ విభూషిణి ఇంద్రకీలాద్రివాసిని శ్రీ దుర్గే నమోస్తుతే. వందే మంగళకారిణి వర్ణాలంకృతరాగిణి చిన్ముద్రాంకితహాసిని శ్రీ దుర్గే నమోస్తుతే. నమోస్తుతే నమోస్తుతే శ్రీ దుర్గే నమోస్తుతే. నమోస్తుతే నమోస్తుతే శ్రీ దుర్గే నమోస్తుతే. శ్రీ దుర్గే నమోస్తుతే శ్రీ దుర్గే నమోస్తుతే. ఒకటి అది ఏదన్నా ఇవ్వరా, అది ఎగిరిపోతుంది. జయ దేవ జయ దేవ జయ దీన శరణ్య అనుపమ కారుణ్య విధుశేఖర భారతి గురు పరహంస వరేణ్య జయ దేవ జయ దేవ జయ దేవ జయ దేవ జయ దీన శరణ్య అనుపమ కారుణ్య విధుశేఖర భారతి గురు పరహంస వరేణ్య జయ దేవ జయ దేవ. గురుచరణాంబుజ భృంగా త్యక్తాఖిల సంగా నత జన సదయా పాంగ కృత సంస్కృతి భంగా జయ దేవ జయ దేవ. శరణాంబుజ భృంగ త్యక్తాఖిల సంగా నత జన సదయా పాంగ కృత సంస్కృతి భంగా జయ దేవ జయ దేవ. జయ దేవ జయ దేవ జయ దీన శరణ్య అనుపమ కారుణ్య విధుశేఖర భారతి గురు పరహంస వరేణ్య జయ దేవ జయ దేవ. శృతిశాస్త్రావన దీక్షా నయ బోధన దక్ష శ్రితకల్పక వృక్ష జయ దేవ జయ దేవ. శృతిశాస్త్రావన దీక్షా నయ బోధన దక్ష పతితోద్ధరణ కటాక్ష శ్రితకల్పక వృక్ష జయ దేవ జయ దేవ. జయ దేవ జయ దేవ జయ దీన శరణ్య అనుపమ కారుణ్య విధుశేఖర భారతి గురు పరహంస వరేణ్య జయ దేవ జయ దేవ. ఆస్తికతా సంపోషాస్మిత పూర్వక భాషా భక్తైవాహిత తోష సకలాఘ సుశోష జయ దేవ జయ దేవ. ఆస్తికతా సంపోషాస్మిత పూర్వక భాషా భక్త్యైవాహిత తోష సకలాఘ సుశోష జయ దేవ జయ దేవ. జయ దేవ జయ దేవ జయ దీన శరణ్య అనుపమ కారుణ్య విధుశేఖర భారతి గురు పరహంస వరేణ్య జయ దేవ జయ దేవ. శశిధర శేఖర భారతి యత్యపరాకార నిగమాంతార్థ విచార స్వాత్మైక విహార జయ దేవ జయ దేవ. శశిధర శేఖర భారతి యత్యపరాకార నిగమాంతార్థ విచార స్వాత్మైక విహార జయ దేవ జయ దేవ. జయ దేవ జయ దేవ జయ దీన శరణ్య అనుపమ కారుణ్య విధుశేఖర భారతి గురు పరహంస వరేణ్య జయ దేవ జయ దేవ. జయ దేవ జయ పరహంస వరేణ్య జయ దేవ జయ దేవ. విధుశేఖర భారతి గురు పరహంస వరేణ్య జయ దేవ జయ దేవ. मङ्गलं गुरुश्री। ಚಂದ್ರಮೌಳೀಶ್ವರಗೆ ಶಕ್ತಿ ಗಣಪತಿ ಶಾರದಾಂಬಿಗೆ ಶಂಕರಾಚಾರ್ಯರಿಗೆ ಕಾಲಭೈರವಗೆ ಕಾಳಿದುರ್ಗಿಗೆ ವೀರಧೀರ ಶೂರ ಹನುಮ ಮಾರುತಿ ಚರಣಕ್ಕೆ ಮಲ್ಲಿಕಾರ್ಜುನಗೆ ಚಲ್ವ ಜನಾರ್ದನಗೆ ಅಂಬಾ ಭವಾನಿ ಕಂಬದ ಗಣಪತಿ ಚಂಡಿ ಚಾಮುಂಡಿಗೆ ವಿದ್ಯಾರಣ್ಯರಿಗೆ ವಿದ್ಯಾಶಂಕರಗೆ ವಾಗೀಶ್ವರಿಗೆ ವಜ್ರದೇಗ ಗರುಡಾಂಜನೇಯರಿಗೆ ತುಂಗಭದ್ರೆಗೆ ಶೃಂಗನಿವಾಸಿನಿಗೆ ಶೃಂಗೇರಿ ಪುರದೊಳು ನೆಲಸಿರುವಂತ ಶಾರದಾಂಬೆಗೆ ಸಚ್ಚಿದಾನಂದ ಶಿವ ಅಭಿನವ ನೃಸಿಂಹ ಭಾರತಿಗೆ ಚಂದ್ರಶೇಖರ ಭಾರತಿ ಗುರು ಸಾರ್ವಭೌಮರಿಗೆ ಚಂದ್ರಶೇಖರ ಭಾರತಿ ಗುರು ವಿದ್ಯಾತೀರ್ಥರಿಗೆ ಚಂದ್ರಶೇಖರ ಭಾರತಿ ಗುರು ಭಾರತಿ ತೀರ್ಥರಿಗೆ ಚಂದ್ರಶೇಖರ ಭಾರತಿ ಗುರು ವಿಧುಶೇಖರ ಭಾರತಿಗೆ ಮಂಗಳಂ ಗುರು ಶ್ರೀ ಚಂದ್ರಮೌಳೀಶ್ವರಗೆ ಶಕ್ತಿ ಗಣಪತಿ ಶಾರದಾಂಬೆಗೆ ಶಂಕರಾಚಾರ್ಯರಿಗೆ ಶಕ್ತಿ ಗಣಪತಿ ಶಾರದಾಂಬೆಗೆ ಶಂಕರಾಚಾರ್ಯರಿಗೆ ಶಕ್ತಿ ಗಣಪತಿ ಶಾರದಾಂಬೆಗೆ ಶಂಕರಾಚಾರ್ಯರಿಗೆ. బుద్ధి జ్ఞాన వైరాగ్యాన్ని ప్రసాదించేది గురువు, ముక్తి ప్రదాత గురువు. సర్వజనులకు సద్బుద్ధిని ప్రసాదించాలని, సకల శుభాలలో చేకూర్చాలని ఆ జగద్గురువులని, ఆ గురు పరంపరలో ఉన్నటువంటి గురువుల్ని వేడుకుంటూ జగద్గురు శ్రీ శ్రీ భారతీ తీర్థ మహాసన్నిధానం వారికి, శ్రీ శ్రీ విధుశేఖర భారతీ సన్నిధానం పాదపద్మాలకు సాష్టాంగ నమస్కారాలు అర్పిస్తూ మళ్ళీ శ్రావణ పౌర్ణమి రోజున మనకి అమ్మవారు ఎక్కడ కల్పిస్తే అక్కడ ఈ సౌందర్యలహరి భజన కార్యక్రమం చేసుకుందాం. జై శ్రీరామ్, జై హింద్. చెప్పండి గట్టిగా జై శ్రీరామ్. మరొక్కసారి ఈ దేవాలయం ధర్మాధికారి గారికి, కార్యకర్తలకి అందరికీ కూడా ధన్యవాదాలు చెబుతూ ఆ దుర్గామాతకి పదే పదే నమస్కారాలు చేసుకుంటూ బుద్ధి ప్రయాణిని జ్ఞానప్రదాయిని అని ఆ దుర్గామాతకి మరీ మరీ సాష్టాంగ ప్రణామాలు అర్పిస్తూ ఉన్నాం. సమాప్తం.